उचितं विकल्पं चित्वा रिक्तस्थानानि पूरयत. अहं डैश पठामि. अहं तत्र पठामि. अहं तत्र पठामि. Because कदापि च and सत्यम doesn't match here. बालकाः डैश सायंकाले क्रीडन्ति. सदा. बालकाः सदा सायंकाले क्रीडन्ति. That is, boys always play in the evening time. बालकाः डैश हसन्ति. उच्चैः हसन्ति. Boys are laughing loudly. रचना डैश गच्छति. रचना बहिः गच्छति means रचना is going outside. त्वं डैश सत्यं वदसि. सर्वदा. You are always saying the truth. युवां डैश दिल्ली नगरं वसतः. युवाम् अपि दिल्ली नगरे वसतः. You both are also living in the city of Delhi.